ओमस्ते श्रीकीलमन्त्रस्य शिवऋषेः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रत्यर्थं सप्तशतीपाठाङ्गत्वेन जपि विनियोगः। ओम नमः चण्डिकायै। मार्कण्डे उवाच ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारणे सर्वमेतद्विज्ञानमन्त्राणां विकल्कं सोऽपि क्षमवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्तु चाटनादीनि वस्तूनि सकलानपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यते न मन्त्रो न स्तन् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्यते सर्वमुच्चाटनादिकं समग्रानपि सिद्ध्यन्ति लोकशङ्कामिमाङ्घ्रः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्रतीर्ण च पुण्यस्य तां यथावन्त्राणां सोऽपि क्षेममाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्यामष्टाम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथा सा प्रसीदति। इन्द्ररूपेण क्लेन महादेवेन क्लितं यो निष्कलां वैद्यानां नित्यं जपति संस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यततस्तस्य भवं क्वापि हि जायते नापि मृत्युवंशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्यकुर्वन्ति न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुद्धे सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं। स्नैस्तु जाप्यमाने अस्मिन् स्तोत्रे सम्पत्तिरुच्यते भवेत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यमारोग्यसम्पदः शत्रुहानिः परो मोक्षः अस्तु यतेषां न किञ्चन। ओम सत्याः सन्तु मम कामाः